लोहित मांसपिंडम यत् साधारणतया स्वीक्रियते तस्यैव नाम हृदयम्। किन्तु उपनिषदः हृदि अयति, हृदये अंतर्मुखतया गच्छति गमयति इति हृदि हृदयम् रहस्यं वा। हृदयं गुहायां सन्निविष्टः यद्वा पुरि तर्ह्येव प्रोक्तं हृदि हृता नाम हृदयस्य नाड्यो। तत् यतो हि हृता नाम नाड्यः भवन्ति अत एव हृता अय गत्यर्थकधातुः गम्यते इति हृदयम्। सूत्रकारोऽपि स्थानादिव्यपदेशात् च अवस्थितेरिति काशकृत्स्नः और ब्रह्मणि हृदयान्तसञ्चरणं जीवे तु अणौ तत् सुघटम्। हृदये जीवस्य सञ्चरणं भवति ऋषिवर्तमसु पूर्वदृशः। ऋषिः जीवः वर्तमानि वर्तम अर्थात् नाडी नाड्यः नाडीषु जीवस्य यथा सञ्चरणं भवति तद्भवति ऋषिवर्तमसु। ऋषिवर्तमसु कूर्पदृशः कूर्पदृष्पानः ये साक्षात् महावाक्यार्थम् अधिगन्तुं न शक्नुवन्ति ते च तेषाम् अत्र नाडी इत्यादि रूपेण हृदयविद्यया तेषां कृते उपासना विधीयते। तेषां भवति अर्चिरादिमार्गेण अर्चिरादिमार्गेण मध्यनाड्या सुषुम्नानाड्या देवलोकप्रतिपत्तिः। प्रसिद्धतरस्यैव लक्षणत्वात् तस्माद् अनन्तरमन्त्रश्रुतहृदयान्तः सञ्चरण बहुधा जायमानत्वलिङ्गबलेन पूर्वापरसन्दर्भ सन्निधापित जीव विषयमन्त्रान्तर्गत शब्दार्थ प्रत्यभिज्ञान भूयस्त्वबलेन मंत्रोपक्रमगत प्रतिसमर्पितम् एकं द्युभुवादि आधारलिंगं पाठ्यं तदौपचारिकं नेतव्यम् इत्याशंका निराकरणार्थं सूत्रं प्रकरणात् च। यस्य प्रकरणात् च इत्यस्य भाष्यं पठ्यते शिवमुनिजी निर्गतः किम् अस्ति वा? त्रिपाठी जी अलसंत किन्तु अंतर्यामितया तत्रावस्थानमात्रं प्रसिद्धं या आत्मनितिष्ठन् इत्यादि श्रुतिषु अत एव सूत्रकारोऽपि स्थानिव्यवदेशात् अवस्थितेरिति कार्येतु जातम् प्रकरणात् च। प्रकरणमिदं मुण्डकोपनिषदि मुण्डकोपनिषदि कस्मिन् भगवो विज्ञाते सर्वं विज्ञातं भवति इत्येव भवति प्रकरणम् इति उपक्रम्यम् आरभ्य आसमाप्ति बहुतरश्रुतिलिङ्गादिनियमितं भूतयोनेः अक्षरस्य परब्रह्मणः यदेतद् दृश्यत्वादि गुणकः इत्यधिकरण एव व्यवस्थापितम्। तथा च प्राकरणिक पूर्वापर मंत्रगतानि ब्रह्मविषयानि बहूनि श्रुतिलिङ्गानि समनन्तरमन्त्रगतलिङ्गत्वयापेक्षया बलयन्ति बलवन्ति बली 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 बलवत्तराः सन्ति। ते च लिङ्गे हृदयेषु योगिदृश्य सूक्ष्मरूपवती जायमानो अजायमानो बहुधा विजायत इति श्रुत्यन्तरप्रसिद्धैः ऐच्छिकविग्रह परिग्रह रूप बहुविध जननवती परब्रह्मणि परम शिवे अपि उपपद्येते। यद्यपि अन्तः अजायमानो अन्तः नाम अजायमानो बहुधा विजायते इति जीवपरः अस्य अर्थः जीवपरः भवति तथापि परब्रह्मणि परमशिवेपि उपपद्येते। योगी दृश्य सूक्ष्म रूपवती अजायमानो योगिनां यथा कायव्यूहादि निर्माण सिद्धिर्भवति जीवस्यापि इन्द्रादीनामपि अत्र एवमेव भवति। रूप तत्र इंद्रो मायाभि पुरुरूप ईयते इत्यादिवत् तत्र बहुधा विजायते अर्थात बहुधा अभिजायते। अस्माकं पाठः किं वर्तते? बहुधा विजायते बहुधा विजायते। यो बहुविवर्य बहुधा विजायते
अभ्यासंवृता पृथिवीरसाच्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मत्यस्य देवत्वमाजानवग्रे वेदाहमेतं पुरुषं महान् तावत्यवर्णन् तवसः परस्ताता कमेव पीत्वा तिमृत्योमेति नान्यः पन्था विजायते। नय नय नान्या पंथा विद्यते यनाय प्रजापतिश्चरति गर्भे अंतरजायमानो पौधा विजायते। तो ये प्रजापतिश्चरति गर्भे अंतरजायमानो अत्र जीव विषयः इति कैश्चित् भाष्यकारैः अस्य जीवपरो अर्थः बहुधा विजायते बीजभकारः वर्तते अस्माकं शाखायां भकारः वह वकारः वकारः बहुधा विजायते। अच्छा योगी प्रजापतिश्चरति गर्भे अंतर्जायमानो बहुधा विजायते अभिजायते वा ये दशमी स्वामी चरण। हाँ हाँ पश्यतां पश्यताम् इति श्रुत्यंतर प्रसिद्ध ऐच्छिक विग्रह परिग्रह विजायते इति ऐच्छिक विग्रह परिग्रह रूप जननवती परब्रह्मणि परमशिवे अपि उपपद्येते प्राकरणिक शब्दा प्राकरणिक शब्दार्थ प्रत्यभिज्ञाय प्रत्यभिज्ञाश्च सन्निहित शब्दार्थ प्रत्यभिज्ञातो बलीयः सन्ति च ये प्राकरणिक अर्थ प्रतिभिज्ञा सन्निहित शब्दार्थ प्रतिभिज्ञाम् अपेक्षा बलवान् भवति बलीयस्त्व बलीयः सन्ति प्राकरणिकेषु यज्ञः सर्व इत्येषा महिमा भवेदिप्ये ब्रह्मपुरे हि एष व्योमनाम्ना प्रतिष्ठितः ये यः सर्वज्ञः यः सर्वविद् दो वकारो सन्ति स्वामी। तौ वकारः पिजायते बहुधा पिजायते यः सर्वज्ञ सर्वविद्येष महिमा भुवि ब्रह्मे ब्रह्मपुरे ह्येष व्योमनाम्ना प्रतिष्ठितः नायमात्मा प्रवचनेन लभ्यः यस्मिन् लोका निहिता लोकिनश् तदेतदक्षरं ब्रह्म स प्राणास्तु वाङ्मनः न वेदैतत्परं ब्रह्म धाम यत्रैव निहितं भाति शुक्रम् अस्मिन् मन्त्रे प्रगरिणिनि ब्रह्मणि अपि आत्मशब्दो लोकादि आश्रयत्व प्रतिपादनं कृतम् उत्तरनारायण सूक्तं स्मर्यते त्रिपाठी जी जी स्वामी चरण। उत्तरनारायण सूक्तं स्मर्यते अभ्यः संवृतः इति वा पृथिव्यै रसाच्च कर्मणः कर्मणः समवर्तताग्रे तस्य तुष्टा विदद्रूपमेदि तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमृत्यमेति नान्यः पन्था विद्यते नाय। प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीराः तस्मिन् तत्तुर्ब्रुवनानि विश्वा। विजायते इति एव पाठः समीचीनः जी दिव्ये ब्रह्मपुरे येष व्योम यत्र प्राकरणिको अर्थः सन्निहित शब्दार्थम् अपेक्षा बलवान् बलवत्तरः कथं भवति अस्य मीमांसा चलति तत्र उदाहरणं दीयते यः सर्वज्ञः सर्वविद् यस्यैष महिमा भुवि दिव्ये ब्रह्मपुरे हि एष व्योमन्यात्मा प्रतिष्ठितः तो अत्र ब्रह्म इत्यस्य पर्यायत्वेन आत्मशब्दस्य ब्रह्म इत्यपि प्राकरणिको अर्थः वर्तते यस्मिन् लोका निहिता लोकिनश्च यदेतदक्षरं ब्रह्म स प्राणस्तु तदु वाङ्मनः न वेदैतत्परं ब्रह्मधाम यत्रैव निहितं भाति शुभ्रम् अस्मिन् प्रकरणे ब्रह्मणि आत्मशब्दो लोकादि आश्रयत्व प्रतिपादनं च तेन किं सिद्ध्यति यथा ब्रह्मणा लोकाश्रयत्वं तथैव आत्मनस्य लोकाश्रयत्वम् ब्रह्मणि आत्मशब्दो लोकादि आश्रयत्व प्रतिपादनं च अतः प्रकरणानुसारी एव अस्य मन्त्रस्य अर्थो ग्राह्यः इत्यभिप्रेत्य व्याचष्टे न तु सन्निहित शब्दार्थ प्रत्यभिज्ञानं तत्र अत प्रकरणात् च इति सूत्रस्य उपोद्बलकत्वेन अत्र युक्तिः दीयते प्रकरणात् च प्रकरणम् अत्र माण्डुक्यश्रुतिः का श्रुतिः
यस्य कस्मिन् भगवो विज्ञाते सर्वमिदं विज्ञातं भवति अस्य एव भवति उपक्रमः। अथ परः ननु यद्यस्मिन् अधिकरणे भूतयोन्यधिकरणप्रसिद्धम् अक्षरप्रकरणम् अविचलं मास्ते कथं अंतर्गते मन्त्रे वायुवादिपरत्वपूर्वपक्षोत्थानं वायुलिङ्गादिकं ब्रह्मप्रकरणात् बलीय इति तत्र उक्तं शोभनं तत्र प्रागणिको अर्थः सन्निहितार्थात् तत्र बलवान् भवति बलवत्तरः भवति किन्तु अस्मिन् मन्त्रे भूतयोन्यधिकरणप्रसिद्धम् अक्षरप्रकरणम् अविचलं मास्तु कथं तदन्तर्गते मन्त्रे पूर्वपक्षोत्थानं वायुलिङ्गादिकं ब्रह्मप्रकरणात् बलीयः अक्षरः अक्षर ब्रह्मण ये अक्षर इति पदेन ये अक्षराम्बरधते तत्र एकं सूत्रम् अग्रे वर्तते अत्र तु अक्षरः अस्यैव अक्षरस्य प्रशासने गार्गी सूर्या चन्द्रमसौ विधृतः तिष्ठेते वर्तते तिष्ठतः तो अत्र अक्षरस्य अक्षर इति पदेन वायुलिङ्गं ब्रह्मप्रकरणात् वायुलिङ्गम् अत्र बलीयान् भवति। तो अत्र तु प्राकरणिको अर्थः अवरः जातः और अस्य ये प्रसक्तार्थः अर्थात् सन्निहितशब्दार्थः तस्य प्राधान्यं जातं तत् कथम् अभूत् अत्र उच्यते अस्ति खलु अस्मिन्नेव प्रकरणे श्रुतिलिङ्गादि नियमित अन्यविषयस्तव विषयस्तत्र तत्र मन्त्रः यथा काली कराली मनोजवा च सुलोहिता लोहित धूम्रकृष्णा इति उपन्येः सर्वेषाम् इव मन्त्राणां सर्वेषामेव तत्र एकस्मिन्नेव मन्त्रे प्राकरणिको अर्थः न भवति। तो तत्र श्रुतिलिङ्गादि नियमितान् विषयाः तत्र ब्रह्मप्रकरणे बहुविधाः सन्ति। तेषु कः बलीयान् इति अत्र उच्यते। एषोऽनुरात्मा चेतसा वेदितव्यः इत्यादि जीवविषयः एवं यस्मिन् द्यौरिति मन्त्रोऽयं ब्रह्मप्रकरणगतोऽपि वायुलिङ्गादिबलाद् अन्यविषयः स्यात्। ननु तर्हि काली कराली इत्यादि मन्त्रान्तरवद् अयमपि कश्चन मन्त्रो अन्यविषयोऽस्तु तावता ब्रह्मप्रकरणस्य किं हीयते। अच्छा ये पूर्वपक्ष एव अन्यविषयोऽस्तु तावता ब्रह्मप्रकरणस्य किं हीयते यदर्थो अस्य ब्रह्मविषयत्वप्रसाधनप्रयासः न चास्य मन्त्रस्य ब्रह्मपरत्वप्रसादनेन विद्यायाम् एतन्मन्त्रप्रतिपाद्यः कश्चित् पूर्व उपास्य गुणविशेषादिर्लभ्यते। अक्षरे जगदाश्रयत्वगुणस्य इतरपरित्यागस्य प्राकरणिकैः यस्मिन् लोकाः निहिताः तदेवाक्षरं सौम्य विद्धि मन्त्रान्तरैरलभ्यत्वात्। स्पष्टं भवति न वा जी कोविवट्टी शिवमणि जी स्वामी जी प्राकरणिको अर्थः सन्निहितार्थम् अपेक्षा सन्निहितार्थ प्रत्यभिज्ञा बलवत्तरा भवति इत्यस्य इत्यत्र वादिनः अत्र प्रत्यवस्थितः पूर्वपक्षः प्रत्यवस्थितः तत्र अस्मादेव मुण्डकश्रुतिः एव तत्र उदाह्रियते। अस्मिन् प्रकरणे विद्यायां कस्यचिद् अतिशयस्य अलाभात् न च सिद्धान्ते प्रधानस्य अभ्युपगमात् प्रधानपूर्वपक्षनिराकरणार्थम् अधिकरणं स्यात् इति वाच्यम् अचिदुजातम् इतः कस्यचिद् अतिशयस्य अलाभात् बाह्य ब्रह्मप्रकरणगतस्य मन्त्रस्य प्रधानपरत्वेऽपि तत्परतन्त्रप्रधानस्यैव सिद्धिः इति सिद्धान्ताभिमत
स्वतंत्र प्रधान सिद्ध्य प्रसंगात् अत्र प्रधानपरत्वेपि यदि जीवपरत्वं तर्हि प्रधानपरत्वेपि का हानिः इति युक्त्या यदि जीवपरत्वे का हानि ब्रह्मपरत्वे तत्र जीवत्वे सति अपि तत्र ब्रह्मत्वं न व्येति ब्रह्मत्वे बाधा न आयाति ब्रह्मपरत्वे बाधा न भवति एवं प्रधानपरत्वेपि एवमेव स्यात् इति तत्र वादिना प्रतिपादितं प्रधानपरत्वेपि तत्परतन्त्र प्रधानस्यैव सिद्धिः सिद्धान्तम् अभिमत सिद्धान्त अनभिमत स्वातंत्र्य प्रधान सिद्ध्य प्रसंगात् तेन सिद्धान्तिना तु प्रधानस्य स्वातन्त्र्येण एव प्रधानस्य द्युभवादि आधारत्वं सर्वान्तर्यामित्वं निराक्रियते तो तत्र यदि किं प्रधानपरत्वेपि तत्परतंत्र प्रधानस्य यदा ये भवता ये अंतराधिकरणे स्मर्यते क्षेमं मणिजी जी स्वामी। विष्णु तत्र आदित्यमण्डलान्तरवर्ती पुरुषस्य हिरण्मयस्य पुरुषस्य एव जगत्कर्तृत्वं सर्वभूतयोनित्वं तत्कथं भवति परमेश्वराभेदेन यतो हि परमेश्वराभिन्नम् अतैव आदित्यमण्डलान्तरवर्तिनः पुरुषस्य एव जगत्कर्तृत्वं सिद्ध्यति न तु स्वातन्त्र्येण तो तद्वत् प्रधानस्य भी स्वातन्त्र्येण यद्यपि सिद्धान्तिना तत्र द्युभवादि आधारत्वं वा सर्वान्तर्यामित्वं वा न स्वीकृतं तथापि तत् पारतन्त्र्येण परतन्त्रप्रधानस्य इह अक्षरात् परतः परा इति अक्षरपदेनैव श्वेताश्वतरतैत्तिरीयादि उपनिषदो ऊर्जा उपनिषदो मंत्रेण इव यस्मिन् द्यौरिति मंत्रेण अभिप्रतिपादने विरोधाभावादिति चेतुच्यते वायु पूर्वो पक्षे तमेवैकं जानथ अन्यावाचा विमुञ्चत इत्यनेन अक्षर विद्यांगभूतायां गति अनुस्मृत्यादि अतिवाहिक देवतास्तु वायुरेक एव स्मर्तव्यो नार्चिरादय इति लप्यते अनेन आतिवाहिका तत्पुरुषा अमानवा इत्यपि वायुरेव भवति इति अप्पय्य दीक्षितेन साधितम् सिद्धान्ते तु विद्यान्तरवद अर्चितादयो अपि स्मर्तव्या इत्यस्ति फलभेदः प्रधान जीव पूर्वपक्षौ तु दृष्टान्तार्थौ यथा हि अतत् शब्दात् द्युभवाधारौ न प्रधानं न वा जीव एवं न वायुरपि तत्र क्वचित् विषयवाक्यान्तरे ब्रह्मपरत्वनिर्णय उपयोगिनी न्यायविशेषयोगिनो न्यायविशेषस्य व्युत्पादनार्थौ वा प्रधानजीवपूर्वपक्षौ न तु ब्रह्मप्रकरणात् यस्मिन् द्यौरिति मन्त्रप्रतिपाद्यं ब्रह्मैव न तु जीव इति प्रयुक्तम् ननु पूर्वपक्षः ननु ब्रह्मप्रकरणात् यस्मिन् द्यौरिति मन्त्रप्रतिपादितं ब्रह्मैव न तु जीव इति युक्तं ब्रह्मण एव जीवरूपत्वात् ब्रह्मण एव साक्षात् ब्रह्मण तर्हि एव पूर्वमेव राद्धान्तितं परमेश्वर एव इति अनेन सर्वेषां जीवप्रधानादीनां निषेधः जायते और भङ्ग्या वायुरपि अत्र वायुः अपि इति ब्रुवाणाः अत्र अन्येपि सन्ति पूर्वपक्षिणः ब्रह्म वायु न तु जीव इत्युक्तं ब्रह्मण एव जीवरूपत्वात् तस्मिन् खलु विज्ञाते सर्वमिदं विज्ञातं भवति इति उपक्रमेण ब्रह्मवेद ब्रह्मैव भवति इति उपसंहारेण च ब्रह्मजीव अभेदे तात्पर्यावसायात् समाने वृक्षे इति मंत्रे तयोर्भेद विपदेशस्तु असिद्धः समाने वृक्षे परिषस्व जाते अत्र भेद विपदेशः न सन्ति तत्र अभेद पक्षे मंत्रस्य द्वितीयः उत्तरार्थः प्रमाणम् यदा पश्यति रुग्मवर्णम् इत्यस्य उभयोः अभेदपरो अभेदपरे द्वितीयः मन्त्रार्थः तत्र
प्रमाणं भवति। प्रथमे तु यत् सर्वेभ्यः भेदस्तु सर्वेभ्यः अन्यथापि भेद एव सर्वेभ्यः उपलभ्यते। तत्र भेदे यदि शास्त्रमुखेन गुरुवसत्या गुरुवसदनेन अपि भेद एव अधिगम्यते तर्हि एतेषां किं प्रयोजनं? तत्तु सहजता तत्तु वेदज्ञानं तु सर्वेषां सहजं भवति एव। अन्यदि यस्य महिमनो अन्येन कथमपि प्राप्तुं न शक्यतया अस्य महिमानम् इति अस्य अज्ञानतिरोहित ब्रह्मभावाविर्भाव भावपरत्व एव सद्भावात्। अस्य अज्ञानतिरोहित ब्रह्मभाव आविर्भावपरः अस्य अज्ञानतिरोहित ब्रह्मभावः यावद् भवति तदानीं भवति अनीशया सूचति मुह्यमानः इत्यादि जीवभावः। यदा जुष्टं यदा पश्यति अन्यमीशम् इत्यस्य पूर्वार्धे देहात्मभ्रमेण शोक शोकवत् तया उक्तं स्वात्मानं यदा देहाद् अन्यम् ईशं ब्रह्म भिन्नं च पश्यति इत्येवमर्थः इत्येवम् अर्थपरत्व उपपत्तेः इत्याशंका निराकरणार्थं द्वितीयं सूत्रं प्रवृत्तं स्थिति अदनाभ्याम्। प्रकरणाच्च इति सूत्रं स्पष्टं जातं न वा? जी स्वामिचरण। प्रकरणात् इति सूत्रम् एकस्मिन् द्युभुवादि एव द्युभुवादि एतेषां सर्वेषां समाहारः। तत्र पौर्वापर्य अनुसन्धानं विना स्वातन्त्र्येण यस्य कस्यापि सूत्रस्य अर्थः सम्यक् न लगति। जी स्वामी। तो अस्य प्रकरणात् इत्यस्य वायोः अपि तत्र द्वासुपर्णा सय्यासखाया समानं वृक्षं परिषत्सु जाते अन्यः पिप्पलं स्वादुवत्ति अनश्नन्नन्यो विचाकशीति इति जीवस्य कर्मफलात् फल अदनम् उक्त्वा अनश्नता एव दीप्यमानस्य अविहनात् च। तस्मात् अर्थान्तरभूतः परमेश्वर एव द्युभुवादि आयतनम् इति निर्णयः। स्थिति अदनाभ्याम् इत्यपि इत्यनेनपि जीवस्यैव तत्र अर्थान्तरभूतः परमेश्वर एव द्युभुवादि आयतनम् इति निर्णयः। अग्रे पठ्यतां द्युवहेतु समाप्तं जातम्। होमादिकरणं स्वः अच्छा ये द्युभुवादिकरणं स्थित्यदनाभ्याम् भेदविदेशादिति व्यवहितं सूत्रम् इह अनुवर्तते। ततश्च अयं सूत्रार्थः। अग्रे पठ्यतां पंडित जी। द्वापरणाय मंत्रे तयोरन्यः इत्यने इति अनस्पन्दन्य इति च जीव ब्रह्मणोरेव परस्पर अभेदो व्यपदिश्यते। अभेदः नास्ति विच्छेदः परस्पर भेदो इत्येव विच्छेदः समीचीनम्। जी परस्पर भेदो व्यपदिश्यते। स च अति अनस्नन् अभिचाकशीति इति अत्रत्वा अनसन स्थिति रूप परस्पर विरुद्ध धर्माभ्याम उपादान पूर्वकम एव व्यपदिश्यते। तस्माद् उपपत्ति रूप तात्पर्य लिंगोपब्रह्मित भेद व्यपदेशात् संसारिणः अर्थांतरभूत एव परमेश्वरः प्रकरण प्रतिपाद्य इति तत्प्रकरणात् स एव द्युभू आदधार द्युभू आदि आधारः एवं विच्छेदः द्युभुवादि आधारः इति युक्तम् इत्येवं सूत्रार्थम् अभिप्रेत्य व्याचष्टे द्वासुपर्णा इत्यादिना सर्वविज्ञान प्रतिज्ञानं विशिष्ट शिवाद्वैत रूपे सविशेषाद्वैते एव उपपन्नम्। ब्रह्मवेद ब्रह्मैव भवति इत्येतत् ब्रह्मसदृशो भवति इति तदर्थकम् इति भाष्य एव तत्र तत्र उपपादितम्। अस्य सर्वविज्ञान प्रतिपादनं किम्? यद् विज्ञानेन भगवो विज्ञाते सर्वं विज्ञातं भवति। वेगविज्ञानेन सर्वज्ञानेन सर्वविज्ञान प्रतिपादनं तर्ह्येव संभवति यदि विशिष्ट शिवाद्वैत रूपे। यदि शिवाद्वैत
ये विशिष्टशिवाद्वैते तत्र चिदचिद्विशिष्टशिवाद्वैतम् अत्र नास्ति। यदा श्रीवैष्णवानां विशिष्टाद्वैतं भवति तद्वद् विशिष्टशिवाद्वैतः तत्र चिदचिद्विशिष्ट द्वैतं न भवति, किन्तु अद्वैतम् एव। विशिष्टशिवाद्वैतरूपे एवं विच्छेदः स्यात्। द्वितीयः सविशेष अद्वैत एव उपपन्नः। नो चेत् अन्यत्र सर्वविज्ञानेन सर्वविज्ञानं न भवति। एकविज्ञानेन एकविज्ञाने यदि क्वचित् भेदविपेक्षया कस्मिंश्चित् देशे किमपि विज्ञाते सति सम्पूर्णस्य ज्ञानं तत्र न भवति, न सिद्ध्यति। न च तत्र ब्रह्मणः ज्ञानेन ब्रह्मभावः अन्यत्र अन्येषां दर्शनेषु सिद्धान्ते सिद्ध्यति। ब्रह्मवेद ब्रह्मैव भवति इत्येतत् ब्रह्मसदृशो भवति इत्येतदर्थकम् इति भाष्यम् एव तत्र तत्र उपपादितम्। ब्रह्मवेद ब्रह्मैव भवति इत्यस्य को अर्थः भवतां मते? क्यों जी शिवमुनि जी? जी स्वामी चरण। ब्रह्मवेद ब्रह्मैव भवति अस्य अर्थः एभ्यः किं क्रियते? अन्येभ्यः ब्रह्मसदृशो भवति। ब्रह्म सदृशो भवति। ब्रह्मणि सद्वितीयत्वं तत्र प्रसक्ष्यति। ब्रह्मणि सद्वितीयत्वमपि आयास्यति, सद्वितीयत्वमपि स्यात् और ब्रह्मसदृशो भवति। तत्र सादृश्यतादात्म्यम् अत्र न स्वीक्रियते। अद्वैते शिवाद्वैते वा शैवाद्वैते वा स्यात्, ब्रह्माद्वैते वा स्यात्, तत्र उभयोः सादृश्यं न भवति। सादृश्यं तर्हि एव भवति चैत्रसदृशः मित्रः, मैत्रीसदृशः। सादृश्येऽपि भेदः भवत्येव स्वामी चरण। भेदः भवति एव, तत्र सादृश्ये भेदः सति भेदे सादृश्यं भवति। तो एव इति सावधारणया किं कृतं रामचंद्र महाभाग? एवम् आचार्य। ब्रह्मसदृशो भवति इत्येतदर्थकम् इति भाष्ये एव तत्र तत्र उपपादितम्। तो ब्रह्मणि सादृश्यं न शक्यते। तत्र कथं सादृश्यं कर्तुं शक्यते आचार्य? तत्र तद्भिन्नत्वे सति तद्गद्भूयो धर्मत्वम्। अतः क्या जगद् जगद्व्यापारवर्ज्यम् इत्यनेन जगद्व्यापारधर्मरहितत्वात् विभोः जीवस्यापि तत्र भोगादौ सादृश्यं वक्तुं शक्यते। जी, भोगादौ अपि सादृश्यं कष्टेनैव भवति। मूलसुपर्णा श्रुतिः तत्र वदति एव अनीशया सूचति मुह्यमानः अनष्टन्नन्यो विचाकर्षीति तयुग्रन्याः पिप्पलं स्वादुवत्ति तु जीवस्य कर्तृत्व भोक्तृत्व सुखित्व दुःखित्वे सति ब्रह्मणः अकर्तृत्वे सुखित्व सुखदुःखाभावे सति तु तत्र सादृश्यं तु कथमपि न सिद्ध्यति। अस्य महिमानम् इति एतद् अपि सोपपत्तिक भेद व्यपदेशानुसारेण यदा ये जानत तुम्हें तुम्हें हो जाई जी गोस्वामी तुलसीदास सी त्योहा वर्तुर् करके कह तुम्हें हुई जाए भगवती सतु प्रविलीयते एव भावम शिवकोशं विहाय सतु परब्रह्म स्वरूपे स्वरूपे स्वसंवेद्यात्मे स्वसंवेद्यात्मनि रामे सत्यमाचार्य। यदि तत्र अद्वितीयः रामः न भवति तत्र पौण्ड्रादिवत् तस्य परत्वमस्य सही में आचार्य। यदा पश्यतः इति अनन्तरम् इतः अग्रे पठ्यते शिवमणि। अस्य महिमानम् इति एतदपि सोपपत्तिक भेद व्यपदेशानुसारेण सदृश महिमा वाप्ति परम द्रष्टव्यम्। यदा पश्यत इति अनन्तरमन्त्रे तत्साम्यापत्तेः कथं कथ्यमानत्वात् तदनुसारेण एषो अनुरात्मा इति अग्रिममन्त्रे तस्मिन् विशुद्धे विभवत्येष आत्मा इत्यस्य विभुवद् आचार रूप तत्साम्य प्राप्तेः विवक्षितत्वाच्च।
अधिकरणार्थम् उपसंहरति इति निर्णयः। अत्र यद्यपि प्राक् ब्रह्मपरतया निर्णीते मुण्डके स्पष्टानि एव ब्रह्मलिङ्गानि, तथापि द्युभू आदि अभाव्याधारो एवं विच्छेदः क्रियते। द्युभुवाद्याधारो वायुः प्रधानं जीवो वा तेन तज्ज्ञानेन वा प्राप्ये ब्रह्मणि शब्दोदिते प्राकरणिक सर्वधर्मान्वय इति पूर्वपक्षकरणात् स्पष्ट ब्रह्मलिङ्गता। इह अमृतस्यैष सेतुः इत्यत्र केनचित् प्रकारेण सेतुशब्दावलम्बेन पूर्वपक्षे निरस्तेऽपि परमतः सेतून्मानसम्बन्धे इत्यधिकरणे प्रकारान्तरेण तदवलम्बनः पूर्वपक्षः करिष्यत इति न पौनरुक्त्यम्। इति द्युभुवादि अधिकरण इस सूत्रार्थ चंद्रिकायाम् अस्माकं मतं इतः पठ्यते भगवत्पादमते द्वितीय पादे अस्पष्ट ब्रह्मलिंगानां वाक्यानां प्रायशः उपास्यत्वेन ब्रह्मणि समन्वयः प्रतिपाद्य अधुना तादृशानाम् एव वायुवानां ज्ञेयत्वेन ब्रह्मणि समन्वयः प्रतिपादयितुं द्वितीयपादो वयम् आरभ्यते। अस्य यस्मिन् द्यौः पृथिवी वान्तरिक्ष स्पष्टं नास्ति स्वामिचरण। उत मनः सह प्राणैः प्राणैश्च सर्वैः तमेवैकजानथ आत्मानम् अन्या वाचो विमुञ्चाथ अमृतशैष सेतु इति मुण्डकवाक्यं विषयः। अत्र द्युभुवादीनाम् उतत्वेन किञ्चित् आयतनं प्रतीयते। तत् किं प्रधानम् उत वायुः उत जीव आहोषित् ब्रह्म इति संशयः। अमृतशैष सेतुः इति षष्ठ्या भेदनिर्देशात् सेतुत्वश्रवणात् जलविधारक मुख्य सेतोः ग्रहण स्वभावाद् गौण सेतु ग्राह्ये मुख्य सेतु अभिनव ग्रहण असंभवात् जल विधारक मुख्य सेतु सेतु इति पदस्य श्रीकण्ठाचार्येण और अप्पय्य दीक्षितेन सेतुः बन्धार्थक धातुः सेतुर्भवति बन्धनार्थक ये कथं रामस्वयं वा बन्धनार्थम् एव सेतु जी संपदा जी संपदा किन्तु धातुः तत्र न उल्लिखितं का धातुः इति न उल्लिखितं नहीं से बंधने इत्येव संपदा सिनोति श्रियबन्धने लिखितं श्रियमस्ति तत्र तस्य सेतुः नो चेत् तत्र ये किं भवति मधुच्छिष्टादिभिः छिद्राणां निरोधः अपि सेतुः एव स्यात्। जी संपदा जी तत्र उदाहरणं दत्तं तादृशे जलविधारक मुख्य सेतोर्ग्रहणाभास ग्रहण असंभवात् गौण सेतु ग्राह्य अत्र मुख्य सेतु बन्धनार्थक मुख्य सेतुः अत्र नाभिप्रेतं किन्तु सेतु इत्यस्य गौणार्थः गौणे अर्थे सेतुः इति लिखितम्। ग्राह्ये मुख्य सेतु अविनाभूत पारवत्व गुणवत् विधारणत्व श्रवणात् ये तो पारवत्वं भवति सेतोः किं मुख्यत्वं पारवत्व गुणः भवति सेतोः मुख्यत्वम् और बन्धनम् और विधारणं तद्भवति मन्ये अमुख्यो अर्थः। वायुर्वा भोक्तुर्जीवस्य भोग्यपञ्चायतनत्वोपपत्तेर्जीवो वा द्युभुवादयायतनं भवितुमर्हति न ब्रह्म इति पूर्वपक्षः। अग्रे पठ्यतां शिवं मुनि तमेवैकं जानथ एतावता पूर्वपक्षः आसीत्। तमेवैकं जानथ आत्मानम् इति आत्मशब्दश्रवणात् विधारणत्वं मात्रस्य सेतुश्रुत्या विवक्षितत्वात् मुक्तप्राप्यत्वव्यपदेशात् आत्मानं प्रधानादिप्रतिपादकशब्दाभावाच्च किनोति बध्नाति इति व्युत्पत्त्या सेतुशब्दस्य विधारकत्वस्यैवार्थस्य लाभात्
तमेवैकं जानथ आत्मानम् अन्यो वाचो विमुञ्चत इति भीतयोः आत्मज्ञान वाग्विमोचनयोः एव अमृत अमृतत्व साधनत्वात् सेतुश्रुत्या संकीर्तनम् इति अंगी इत्यं- अंगीकारात् वा द्युभू द्युभू अध्यायतन ब्रह्मैव युरभुवादियायतनं ब्रह्मैव सिक्तः सूत्रार्थः द्यौश्च द्यौश्च भूश्च द्युभुवौ जी द्युभुवादि यस्य तद् तत् द्युभुवादि जी पृथिव्यन्तरिक्षम् इत्येवम् आत्मकम् इत्यर्थः तस्य आयतनम् अधिष्ठानं ब्रह्मैव उतः स्वशब्दात् सस्य परब्रह्मणो वाचकः य आत्मशब्दः तमेवैकं जानथ आत्मानम् इति श्रुतिः तस्मात् इत्यर्थः। इतः अग्रे आनन्दतीर्थमते द्युभुवार्यायतनं स्वशब्दात् एनं पठ्यताम्। यागतः ये रामानुजमते द्युभुवाद्यायतनं स्वशब्दात् विषयवाक्यं पुरोवत् अत्र द्युभुवादीनाम् आयतनं किं जीवः उत परमात्मा इति संशयः मनः प्रवृतीन्द्रियाधारत्वश्रुतेः उत्तरत्र नाडी सम्बन्धात् जायमान श्रुतेश्च जीव इति पूर्वः पक्षः। निरुपाधिकादिषु परमात्मनोऽपि नाडी सम्बन्ध बहुधा जायमानत्वादेः श्रूयमाणत्वात् न परमात्मा एव द्युः इति सिद्धान्तः। परमात्मनोऽपि नाडी सम्बन्धात् बहुधा जायमानत्वादेः श्रूयमाणत्वात् च अच्छा नकारः नास्ति श्रूयमाणत्वात् च परमात्मा एव द्युभुवाधारः इति सिद्धान्तः इति एतावता तु समानं एव। आनन्दतीर्थमते एकवारं पठ्यताम्। एभ्यः द्वासुपर्णा सयुजा सखाया इत्यस्य अर्थः भिन्नतया क्रियते। जी अस्मिन् द्युः शब्दात् वर्तते अस्मिन् अद्वैतसिद्धिग्रन्थे आगमबाधोद्धार प्रसंगे एभ्यः ऋग्वेदीयः मन्त्रः उदाहृतः। जी विषयवाक्यं समानमेव समानमेव अत्र उक्तं द्युभुवादि आयतनं रुद्रो वा प्रधानं वा वायुर्वा जीवो वा विष्णुर्वा इति संशयः रुद्रो वावलोकाधारः प्राणानां ग्रन्थिरसि रुद्रोऽस्वाभिशान्तकः प्राणेश्वरः कृतिवासाः पिनाकी मनो वै रुद्र ओतं च प्रोतं च इति श्रुत्यन्तरेषु द्युभु आदि आयतनत्वमनः प्राणाधारत्वादीनां सूयमानत्वात् रुद्रो वा यद्भूतं च भवन् च भविष्यन् च इति आचक्षते। आचक्षते आकाश एव तदोतं च प्रोतं च इति श्रुत्यन्तरसमाख्यानात् प्रधानं वा अरा इव रथनाभौ संहता यत्र नाड्यः स एषोऽन्तक्षरते बहुधा जायमानम् इति जायमानत्वलिङ्गात् जीवो वा वायुर्वाव इत्यादिषु वायु आदि समाख्यानात् वायुर्वा वायुर्वा स्यात्। जायमानत्वलिङ्गस्य कथमपि विष्णुवा सम्भवेन तत्संहिताया वायवादी समाख्याया जीवपक्षस्य च बलत्वेन रुद्रः कृतिवासाः पिनाकी इति बहुरुद्रलिङ्गत्वेन तेषां विष्णौ पर्यवसानासम्भवेन च न विष्णुरिति पूर्वपक्षः। सिद्धान्तस्तु
तमेकं जानथ आत्मानम् इति आत्मशब्दात् अमृतस्यैष सेतुः इति मुक्तप्राप्तव्यपदेशात् रुद्रादीनां प्रापकशब्दाभावात् सोऽन्तकः स रुद्रः स प्राणः स प्राणधृक् स प्राणनायकस्य ईशो यो हरिः रुजं द्रावयते यस्माद्रुद्रः तस्माज्जनार्दनः पिबन्ति ये नरा नाकं मुक्ताः संसार सागरात् तदाधारो यतो विष्णुः पिनाकी इति ततः श्रुतिः कृत्यात्मकमिदं देहं यत्तो वत्वे प्रवर्तयन् कृतिवासः पासास्ततो देवो विरञ्चिष्ट विरोचनात् विरोचनात् इत्यादि श्रुतिस्मृति दर्शनेन रुद्रादि समाख्यानां विष्णौ शावकाशत्वात् अवकाशत्वात् अजायमानो बहुधा विजायते इत्यादि श्रुत्वा किन्तु निर्दोष चैतन्यं मुखाग्नित्यां स्वकां तनुं प्रकाशयति शैवेयं जनिर्विष्णोर्न चान्यथा इति स्मृत्याञ्च विष्णोः प्रादुर्भावलक्षणया लक्षणाया घटजीवादि विलक्षणाय जनैः जनैः तत्र स्पष्टं नास्ति संचरण बहु सिद्ध सिद्धत्वाच्च द्युभुवादि आयतनं विष्णुः एव इति सूत्रार्थस्तु द्युभुवादि आयतनं विष्णुरेव युक्तः स्वशब्दात् स्वशब्दगृहीत ब्रह्मवाचकान् मशब्दात् इत्यर्थः किंचित भेदः वर्तते यानी विष्णुतीर्थमते आनन्दतीर्थमते कृत्तिवासः रुद्रः इति शब्दानां व्युत्पत्तिको अर्थः विष्णुपरः भवति इति साधयित्वा आपाततः सर्वं द्युभुवादि आधारत्वं विष्णोरेव भवति इति साधितम्। ये भुवादिकरणं श्वारविष्यामः। मुक्तप्राप्यता नाम कुतस्मादागतः मुक्तोपसृप्य व्यपदेशात् च मुक्तप्राप्यतया इह प्रतिपादितस्य परमेश्वरस्य प्राप्तिप्रयोजनं निरतिशयसुखं दर्शयति। अच्छा जी। पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्फारणाद रुचिविसरलसत् बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्गारशुण्डक्रियादृक् दन्त्यास्योऽयं हठाद्वः शमयतु दुरितं शक्तिजन्मा गणेशः। एकवारम् अस्य पाठः क्रियते। निरंशसांशभेदेन भगवत्या स्वरूपद्वयं संसूचयन् सृष्टिकालीरूपं सूचयन् मातरं स्तौति। विश्वसंहृतिपदे लयोज्झिते लीयसे यदि निरंशतः शिवे सृष्टिकार्यस्य बहिः पदे क्षिप्तमम्ब जगदाशु गृह्यते। अस्य सृष्टिकाली प्रयुक्तसंहारस्य वर्णनं तन्त्रालोके लिखितम्। सृष्टिकाली प्रयुक्त तत्र एकस्तु सातत्यम् अपि भवति। यत् सृष्टं तदवश्यमेव संहर्तव्यं तस्य संहारः भवति। तो सृष्टिसमकालिकः संहारः सृष्टिसमकालिक एव तस्य किं भवति स्थितिः सृष्टिसंहारक एव सृष्टिसमकालिक एव अनाख्याभासा इत्यादीनां क्रमः कैश्चित् स्वीक्रियते। किन्तु अत्र निरंशप्रलये पूर्वोक्तस्य सा निरंशप्रलयः भवति यस्मिन् प्रलय विश्वस्य कश्चिदपि प्रलयः पुनः प्ररोहाय नावशिष्यते। कालोत्थिता महादेव सानन्दानन्दिनी शिवा चिद्घना युगमध्यस्था अक्षराक्षरगोचर अकुला कलयन्नित्या कालकाली निराकुला सा कला लीयते यस्यां सृष्टिकाली तथा सा स्मृता। सृष्टिकाली नाम अकुला
यत् कालकाली निराकुला या कला भगवत्या भवति, कालोत्थिता या कला भवति, सानंदा नंदिनी शिवा चिद्घना क्षरा अक्षरा क्षरगोचरा अकुला इत्यादि याः कलाः सन्ति, तासु ता सर्वापि कला यस्मिन् लीयन्ते तस्याः नाम भवति सृष्टिकाली। अभैदानीं श्वासोश्वासवायुमार्गं विहाय मध्यस्थवायोः प्राणस्य हरणात् तव कालीति नाम। श्वासोश्वासवायु तंत्र सारे स्वच्छंद तंत्रे भी श्वासोश्वासवायुमार्गं विहाय तत्र कचित् षोडश त्रुटयः भवन्ति। श्वासस्य तावती निश्वासस्य सार्ध एकमात्रा भवति, श्वासोश्वासयोः अन्तराले तद्भवति। एवं मध्यस्थितवायुः श्वासात् पूर्वम् उच्छ्वासात् अनन्तरम्, उच्छ्वासात् पूर्वम् और श्वासात् अनन्तरं यत् मध्यस्थित वायोः प्राणः भवति तस्य हरणात् तम् आहरति। अस्य नाम भवति प्राणापानो ग्रसति च समौ यो मिथो ग्राससक्तः। तो तस्य नाम अतएव तस्याः वैभवम् अत्यद्भुतम् इति प्रशंसामुखेन मातरं स्तौति। लब्धसाम्य पवनद्वयाहृतम् लब्धसाम्य पवनद्वयाहृतम् वातचक्रमधितस्थुषी शिवे वातचक्रमदीतस्तुषी शिवे निर्गमागमपोज्झितान्तरे निर्गमागममपोज्झितान्तरे त्वं स्थितं ग्रससि हि स्थिताम्बिके। त्वं स्थितं ग्रससि हि स्थिताम्बिके। आदौ सृष्टिकालीं निरूप्य इदानीं स्थिति प्रामुख्येन भगवत्याः निरूपणं क्रियते। लब्धसाम्य पवनद्वयाहृतं, पवनश्वास और निश्वासयोः इदानीं समानता भवति। नासातः द्वादशाङ्गुलम् अग्रे प्रवहति, नाभितः द्वादशाङ्गुलं नासाग्रपर्यन्तं श्वास उच्छ्वासयोः यदानीं साम्यता भवति तस्य अन्तराले किं भवति? वातचक्रे स्थिता या भगवती निर्गमागमम् अपोज्झितान्तरे। निर्गमः श्वास निर्गमात् पूर्वम् और प्रश्वासात् निश्वासात् पूर्वं या अन्तराले या सार्ध एक त्रुटिमात्रात्मकम् अवसानं भगवत्याः भवति तस्य नाम तं विहाय तादृशी भूत्वा त्वं स्थितं ग्रससि हि स्थिताम्बिके। तो ग्रससि सम्पूर्णं विश्वं, ग्रससि यद्वा वातचक्रम् अधिष्ठाय निर्गमागमं विहाय तस्य अन्तरालस्था या भगवती त्वं ग्रससि, या स्थितिः तत्र स्थित्वा वा भवती उभयोः ग्रासं करोति। प्राणापानग्रसन निरता या मिथो ग्राससक्तो, प्राणापानयोः युगपदैव ग्रासः। हेम्बिके अपरिमित अद्भुत सामर्थ्यशालिनी श्वास प्रश्वासयो पवनस्य गतिः समानेव न तु विषमा वैषम्ये स्वाभाविकत्वा विरोधात्। सर्वोऽपि जनः श्वास प्रश्वासयोर्न किमपि वैषम्यम् अनुभवति। सुखपूर्वकं साम्यभावेनैव तयोर् आगमसम्भवात् लब्धं निसर्गतः प्राप्तं यत् साम्यं पवनद्वयं तेन आहृतं प्रगुणीकृतं मिथो गमागमविरोधेऽपि निर्वाहाय कार्यनिर्वाहाय एकत्र समायोजितं वातचक्रम् अन्तश्च दशविधवायुमण्डलम् अतितस्तुषि आस्थाय स्थितवती। निर्गमः आगमश्च अनयो समाहारो निर्गमागमं श्वासप्रश्वासं प्राशनिश्वासं वा अपोज्झितं परित्यक्तम्। ये योगिनः पातंजलि अस्य कैवल्यकुम्भकम् इति नाम भवति। उभयोः साम्यं या प्राणापानयोः साम्ये सति
स्वभावतः कैवल्यकं तद्वैज्ञेनापि प्रयत्नेन गुणनिपीडनादिभिः कैवल्यं न भवति तथैव प्राणापानयोः ये स्थैर्यं भवति तो परित्यक्तम् अपोज्झितं परित्यक्तं यस्मिन् मध्यमार्गे तत्र प्राणस्य प्रायशः इडानाडी सम्बन्धः वर्तते पिङ्गलानाडी सम्बन्धः वर्तते अपानस्य इडानाडी सम्बन्धः वर्तते उभयोः अन्तरालस्थे या सार्ध एक त्रुटिः सार्ध एकमात्रा अवशिष्टा तस्य सुषुम्ना तस्याः तस्मिन् काले सुषुम्नानाड्यां प्रवेशः भवति इत्येव प्राणापानयोः युगपत् ग्रासः यदि स्थाने स्थिता त्वं हि निश्चयेन स्थितं मध्यस्थितं प्राणमेव ग्रससि भक्षयसि बलान् निगृह्णासि अत एव त्वं काली प्राणकवलयित्री कथ्यसे संपूर्णं वायुमण्डलं तव हस्ते न स्यात् चेत् तो ये एकस्य केवलं व्यष्टिशरीरे मम शरीरे तव शरीरे चैत्रशरीरे मैत्रशरीरे श्वासप्रश्वासयोः नियामकत्वं तन्न भवति ऊर्ध्वं गच्छति प्राणः अपारः प्रत्यङ्गस्यति मध्ये वामनमासीनः आसीनं विश्वे देवा उपासते स तु वामनः सर्वेषां शरीरेषु स्थित्वा एक एव वामनः प्राणापानयोः गतिं सञ्चारयति तत्र सर्वप्राणिषु अतएव हि निश्चयेन स्थितं मध्यस्थं बलानिग्रह तर्हि गमागम मार्गं विहाय मध्यस्थ प्राणवायु निग्रह सामर्थ्यं नाधिगतं स्यात् प्राणापहार कार्य सौकर्यम् अपि त्वया नावगतं स्यात् तत्र स्मारं स्मारं तव सामर्थ्यातिशयं चकितोऽहं प्रणतोऽस्मीति व्यज्यते महता लाघवेन भवत्या प्राणापानयोः समानतां विधाय तयोरन्तर्वर्ती यत् ये कति भवति कति कला अवशिष्टा त्रयोदश कला प्राणस्य द्वादश कला भवति प्राणस्य तावदेव अपानस्य और उभयोः अन्तर्वर्ती सार्ध एक अर्थात् सार्धद्विकला नहीं त्रिकलात्रयम् तो एवं आहत्य भवति कति कलाः तो मध्यमकलां प्राणापानयोः समीकरणं कृते सति उभयोः प्राणम् उभयोः ग्रासानन्तरम् अन्तर्वर्तिनी या कला अवशिष्टा यदि यदि तव तादृशी कला तव तादृशं सामर्थ्यं न स्यात् चेत् तर्हि कः प्राण्यात् कः अन्यात् इत्यादि प्रसङ्गः स्यात् तो अत एव सर्वसामर्थ्यातिशयात् प्राणापानग्रसननिरति प्राणापानग्रसननिरति प्राप्यते ब्रह्मनाडी सानश्वेता भवति परमादित्यमूर्तिः प्रसन्न ये साम्पञ्चाशिकायाम् अपि वर्तते ओम इत्यन्तर्नदति नियतं यः प्रतिप्राणिशब्दो यः प्रतिप्राणिशब्दः यः प्रतिप्राणिशब्दः प्राणापानग्रसननिरतैः प्राप्यते ब्रह्मनाडी प्राणापानग्रसननिरतैः प्राणापानयोः युगपद् एव ग्रसननिरतैः ग्रसनं यैः अभ्यसितं ग्रसनं ये जानन्ति प्राणापानयोः अत्र अस्मिन् पक्षे तु भगवत्या एव प्राणापानयोः ग्रासः क्रियते या ब्रह्मनाडी प्राप्यते ब्रह्मनाडी सा नः श्वेता भवतु परमादित्यमूर्तिः प्रसन्ना सा प्राणापानयोः सन्धिस्थले स्थिता सा भगवतः सूर्यस्य नाडी सा एव प्रशस्ता अत्र तु नाडी इति पदेन वायुमण्डलं यदि भगवती अस्याः नियामिका न स्यात् चेत् तर्हि जगदान्ध्यं स्यात् सर्वो जनाः निष्प्राणः म्रियेत तो अथ इदानीं मूलाधारादि आज्ञाचक्रादुपरि गत्वा सहस्रारचक्रात् क्षरन्तं सोमरसम् अमृतसहोदरं पिबन्तीं काली शक्तिं स्तौति
या शिखान्तर्हुताश निर्गता या शिखान्तर्हुताश निर्गता धामचक्रमवि अवभिन्दति क्रमात् धाम चक्रमभिन्दति क्रमात् ऊर्ध्वसोमरसपानदीपिता ऊर्ध्वसोमरसपानदीपिता अपि देवि कलये बहिस्थितः। सापि देवी कलये बहिः स्थिता। अत्र शिखान्तर्हुताश निर्गता अर्थात मूलाधार चक्रे नाभिपर्यन्ते अग्निकुंडलिनी रूपेण या भगवती चित्शक्ति रूपिणी निर्गता धामचक्रम अभिवन्दति क्रमात् धामचक्रम अर्थात द्वादश कलात्मकं सूर्यमण्डलम् अवभिन्दति तस्य भेदं कृत्वा भेदनं विधाय ऊर्ध्वसोमरसपानति पिता ऊर्ध्वसोम ऊर्ध्वकुंडलिनी अर्थात सोम कुंडलिनी रूप विशुद्धि आज्ञा सहस्रारा पर्यंतेषु सोमरसपानेन उद्दीपिता सापि देवी कलये बहिस्थिताः सापि त्वां कलये स्वहृदये ध्यायामि तां ध्यायामि इति अस्य संक्षिप्तो अर्थः। अस्य व्याख्या श्वः त्येषामः। बहिस्थिता इति अत्र कश्चित् विभ्रमः भवति। यतो हि या इति स्त्रीलिङ्गं वर्तते निर्गतापि स्त्रीलिङ्गं धामचक्रमपि अवभिन्दति इति स्त्रीलिङ्गम् ऊर्ध्वसोमरसपानति पिता सापि तत्रापि स्त्रीलिङ्गं तो देवी कलये बहिस्थिताम् इति पाठः समीचीनं स्यात्। कथं नो चेत् अन्वयः सम्यक् न भवति। जी सम्पदा स्त्रीलिङ्गेन भवितव्यम्। चलो एतावताद्य विरमामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिके चिदानंद स्वात्मा परमार्थ भासिने।